कोणः मन्दः प्रचोदः कोणस्थपिङ्गलो बभ्रुकृष्णो रौद्रोऽन्तको यमः सौरिशनैश्चरो मन्दः पिप्पलादेन संस्तुतः नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय दान्ताय च वै नमः नमो निर्मंसदेहाय दीर्घश्मशुजटाय नमो विशालनेत्राय शुष्कोदरं नमः पुष्कलगात्राय शूलरोम्णे नमो नमः नमो दीर्घाय शुष्काय कालदंष्ट्राय ते नमः नमस्ते कोटराक्षाय दुर्निरीक्षाय वै नमो घोराय रौद्राय भीषणाय कपाली नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेऽस्तु भास्करे अभयदायिने अधोदृष्टे नमस्तेऽस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यनिस्त्रिंशाय नमो नमः तपसा दग्धदेहाय नित्यं योगरताय च ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसून्वे तुष्टो ददासि वैराज्यं रुष्टो हर्षि तत्क्षण देवासुरमनुष्याश्च सिद्धविद्याधरोरगात्मा त्वया विलोकिताः सर्वे दैन्यमाशु व्रजन्ति ते प्रसादं कुरु मे सौरे प्रणतस्य नमोऽस्तु ते प्रसादं कुरु मे सौरे वरदो यदि मे असि भो एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबल शन्यष्टकं यः प्रयतः प्रातः काले पठेन्नर शनिपीडा विनिर्मुक्तः सर्वान् कामान् अवाप्नुयात् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः यः पठेत् श्रद्धया नित्यं शुचिर्भूत्वा समाहितः तस्य पीडा न जायेत शनिदोषसमुद्भवः सर्वत्र विजयं लभेत् सौरे प्रसादतः यः शृणोति पठेन्नित्यं श्रद्धा भक्तिसमन्वितः तस्य सौरि प्रसन्नात्मा सर्वान् कामान् प्रयच्छति आयुरारोग्यमैश्वर्यं पुत्रपौत्रप्रवर्धन् धनधान्यसमृद्धिं च ददाति शनिरव्ययः इति श्रीमद्दशरथप्रोक्तं श्रीशनैश्चरस्तोत्रं सम्पूर्णम् कृष्णांगाय विद्महे पुत्राय धीमहि तन्नः शनिः प्रचोदयात्।
संरदिपुत्रं यमाग्रजम् छायामार्तण्डसम्भूतं नमामि शनैश्चरम् ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात् कोणस्थपिङ्गुलो बभ्रु कृष्णो रौद्रोऽन्तको यमः सौरिशनैश्चरो मन्दः पिप्पलादेन संस्तुहे नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयङ्कर नमः पुष्कलगात्राय स्थूलरोम्णे नमो नमः नमो दीर्घाय शुष्काय कालदंष्ट्राय ते नमः नमस्ते कोटराक्षाय दुर्निरीक्ष्याय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेऽस्तु भास्करे अभयदायिने अधोदृष्टे नमस्तेऽस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यनिस्त्रिंशाय नमः शराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात् कोणस्थपिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिशनैश्चरो मन्दः पिप्पलादेन संस्तुतः नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयङ्कर नमः पुष्कलगात्राय स्थूलरोम्णे नमो नमः नमो दीर्घाय शुष्काय कालदंष्ट्राय ते नमः नमस्ते कोटराक्षाय दुर्निरीक्ष्याय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेऽस्तु भास्करे भयदायिने अधोदृष्टे नमस्तेऽस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यनिस्त्रिंशाय नमो नमः तपसा दग्धदेहाय नित्यं योगरताय च ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे तुष्टो ददासि वैराज्यमृष्टो हरसि तत्क्षण
देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वया विलोकिता सर्वे दैन्यमाशु विर्जन्ति ते प्रसादं कुरु मे सौरे प्रणतस्य नमोऽस्तु ते प्रसादं कुरु मे सौरे वरदो यदि मेऽसि भोः एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः षण्णष्टकं यः प्रयतः प्रातःकाले पठेन्नरः शनिपीडाविनिर्मुक्तः सर्वान् कामानवाप्नुयात् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः यः पठेत् श्रद्धया नित्यं शुचिर्भूत्वा समाहितः तस्य पीडा न जायेत शनिदोषसमुद्भवा सर्वत्र विजयं लभेत् सौरे प्रसादतः यः शृणोति पठेन्नित्यं श्रद्धा भक्तिसमन्वितः तस्य सौरि प्रसन्नात्मा सर्वान् कामान् प्रयच्छति आयुरारोग्यमैश्वर्यं पुत्रपौत्रप्रवर्धनं धनधान्यसमृद्धिं च ददाति शनिर्व्ययः इति श्रीमद्दशरथप्रोक्तं श्रीशनैश्चरस्तोत्रं सम्पूर्णम् ॐ कृष्णाङ्गाय विद्महे रविपुत्राय धीमहि तन्नः शनिः प्रचोदयात् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छायामार्तण्डसम्भूतं तन्नमामि शनैश्चरम् शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दप्रचोदयात् कोणस्थः पिङ्गलो बभ्रु कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्द पिप्पलादेन संस्तुतः नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरतेऽङ्कर नमः पुष्कलगात्राय स्थूलरोम्रे नमो नमः नमो दीर्घाय शुष्काय कालदंष्ट्राय ते नमः नमस्ते कोटराक्षाय दुर्निरीक्षाय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्ते अस्तु भास्करे अभयदायिने अधोदृष्टे नमस्ते अस्तु समर्पक नमोऽस्तु ते
नीलाय धीमहि तन्नः मन्दः प्रचोदयात् कोणस्थपिङ्गलो बभ्रुकृष्णो रौद्रोऽन्तको यमः सौरिशनैश्चरो मन्दः पिप्पलादेन संस्तुतः नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय तान्ताय च वै नमः नमो निर्मंसदेहाय दीर्घश्मश्रुजटाय नमो विशालनेत्राय शुष्कोदरं नमः पुष्कलगात्राय स्थूलरोम्णे नमो नमः नमो दीर्घाय शुष्काय कालदंष्ट्राय ते नमः नमस्ते कोटराक्षाय दुर्निरीक्षाय वै नमो घोराय रौद्राय भीषणाय कपाली नमस्ते सर्वभक्षाय बलिमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेऽस्तु भास्करे अभयदायिने अधोदृष्टे नमस्तेऽस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यनिस्त्रिंशाय नमो नमः तपसा दग्धदेहाय नित्यं योगरताय च ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसून्वे तुष्टो ददासि वैराज्यं रुष्टो हर्षि तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्याधरोरगात्मा त्वया विलोकिताः सर्वे दैन्यमाशु व्रजन्ति ते प्रसादं कुरु मे सौरे प्रणतस्य नमोऽस्तु ते प्रसादं कुरु मे सौरे वरदो यदि मे असि भो एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबल शन्यष्टकं यः प्रयतः प्रातः काले पठेन्नर शनिपीडा विनिर्मुक्त सर्वान् कामानवाप्नुयात् पुत्रवान् धनवान् श्रीमान् जायते नात्र संशयः यः पठेत् श्रद्धया नित्यं शुचिर्भूत्वा समाहितः तस्य पीडा न जायेत शनिदोषसमुद्भवः सर्वत्र विजयं लभेत् सौरे प्रसादतः यः शृणोति पठेन् नित्यं श्रद्धा भक्तिसमन्वितः तस्य सौरि प्रसन्नात्मा सर्वान् कामान् प्रयच्छति आयुरारोग्यमैश्वर्यं पुत्रपौत्रप्रवर्धन् धनधान्यसमृद्धिं च ददाति शनिरव्ययः इति श्रीमद्दशरथप्रोक्तं श्रीशनैश्चरस्तोत्रं सम्पूर्णम् कृष्णाङ्गाय विद्महे पुत्राय
कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयङ्कर नमः पुष्कलगात्राय स्थूलरोम्णे नमो नमः नमो दीर्घाय शुष्काय कालदंष्ट्राय ते नमः नमस्ते कोटराक्षाय दुर्निरीक्ष्याय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेऽस्तु भास्करे अभयदायिने अधोदृष्टे नमस्तेऽस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यनिस्त्रिंशाय नमो नमः राय विद्महे छायापुत्राय धीमहि तन्नः मन्द प्रचोदयात् कोणस्थत्पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरिशनैश्चरो मन्द पिप्पलादेन संस्तुतः नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयङ्कर नमः पुष्कलगात्राय स्थूलरोम्णे नमो नमः नमो दीर्घाय शुष्काय कालदंष्ट्राय ते नमः नमस्ते कोटराक्षाय दुर्निरीक्ष्याय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय वलीमुख नमोऽस्तु ते सूर्यपुत्र नमस्तेऽस्तु भास्करे भयदायिने अधोदृष्टे नमस्तेऽस्तु संवर्तक नमोऽस्तु ते नमो मन्दगते तुभ्यनिस्त्रिंशाय नमो नमः तपसा दग्धदेहाय नित्यं योगरताय च ज्ञानचक्षुर्नमस्तेऽस्तु कश्यपात्मजसूनवे तुष्टो ददासि वैराज्यमृष्टो हरसि तत्क्षण देवासुरमनुष्याश्च सिद्धविद्याधरोरगाः त्वया विलोकिता सर्वे दैन्यमाशु विर्जन्ति ते प्रसादं कुरु मे सौरे प्रणतस्य नमोऽस्तु ते प्रसादं कुरु मे सौरे वरदो यदि मेऽसि भोः एवं स्तुतस्तदा सौरिर्ग्रहराजो महाबलः षण्णष्टकं यः प्रयतः प्रातःकाले पठेन्नरः शनिपीडाविनिर्मुक्तो
ऋषयः यः पठेत् श्रद्धया नित्यं शुचिर्भूत्वा समाहितः तस्य पीडा न जायेत शनिदोषसमुद्भवा सर्वत्र विजयं लभेत् सौरे प्रसादतः यः शृणोति पठेन्नित्यं श्रद्धा भक्तिसमन्वितः तस्य सौरि प्रसन्नात्मा सर्वान् कामान् प्रयच्छति आयुरारोग्यमैश्वर्यं पुत्रपौत्रप्रवर्धनम् धनधान्यसमृद्धिं च ददाति शनिर्व्ययः इति श्रीमद्दशरथप्रोक्तं श्रीशनैश्चरस्तोत्रं सम्पूर्णम् ॐ कृष्णाङ्गाय विद्महे रविपुत्राय धीमहि तन्नः शनिः प्रचोदयात् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छायामार्तण्डसम्भूतं तन्नमामि शनैश्चरम् ॐ शनैश्चराय विद्महे छायापुत्राय धीमहि तन्नः मन्दः प्रचोदयात् कोणस्थः पिङ्गलो बभ्रु कृष्णो रौद्रोऽन्तको यमः सौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः नमः कृष्णाय नीलाय शितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरतेऽङ्कर नमः पुष्कलगात्राय स्थूलरोम्रे नमो नमः नमो दीर्घाय शुष्काय कालदंष्ट्राय ते नमः नमस्ते कोटराय